अथा शिवस्तवराजः श्रीपद्मपुराणे ब्रह्मनारदसंवादे श्रीगणेशाय नमः। सूत उवाच एकदा नारदो योगे परानुग्रहतत्परः विमत्सरो वीतरागो ब्रह्मलोकमुपाययौ। तत्र दृष्ट्वा समासेनं विधातारं जगत्पतिं प्रणम्य शिरसा भूमौ कृताञ्जलिर्भाषत। नारद उवाच ब्रह्मं जगत्पते तात नतोऽस्मि त्वत्पदाम्बुजं कृपया परया देव यत्पृच्छामि तदुच्यताम्। श्रुते शास्त्रपुराणानि त्वदास्यात् संश्रुतानि च तथापि मन्मनो याते सन्देहं मोहकारणं। सर्वमन्त्रादिको मन्त्र सदा जाप्यः क उच्यते सर्वध्यानादिकं ध्यानं सदा ध्येयमिहास्ति किम्। वेदोपनिषदां सारमायो श्रीजयवर्धनं मुक्तिकाङ्क्षा परैर्नित्यं कहस्तव पठ्यते बुधै। इमं मत्संशयं तात स्वं भेत्तासि न कश्चन ब्रूहि कारुणभावेन मह्यं शोषोषवेहितं। श्रुत्वाङ्गजवचो वेदा हृदि हर्षमुपागतः देवदेवं शिवाकान्तं नत्वा चाह मुनीश्वरम्। ब्रह्मोवाच साधो पृष्टं महाप्राज्ञ लोकानुग्रहतत्परा तत्सर्वं ते प्रवक्ष्यामि गोपनीयं प्रयत्नतः। प्रणवं पूर्वमुच्चार्य नमः शब्दं समुच्चरेत् स चतुर्थ्यैकवचनं शिवं चैव समुच्चरेत्। एष शैवो महामन्त्रः षड्वर्णाख्यो विमुक्तिदः सर्वमन्त्रादिकः प्रोक्तः शिवेन ज्ञानरूपिणा। अनेन मन्त्रराजेन नाशयितुं न शक्यते तच्च पापं न पश्यामि मार्गमाणोऽपि सर्वदा। अयं संसारदावाग्निर्मोहसागरवाडवः तस्मात् प्रयत्नतः पुत्र मन्त्रो ग्राह्यो मुमुक्षुभिः। मातृपुत्रादिहायोऽपि वेदधर्म विवर्जितः सकृदुच्चारणादस्य सायुज्य मुक्तिमाप्नुयात्। किं पुनर्वक्ष्यते पुत्र स्वाचार परिनिष्ठितः सर्वमन्त्रान् विसृज्य त्वामिमं मन्त्रं सदा जप। ध्यानं तेऽहं प्रवक्ष्यामि ज्ञात्वा यन्मुच्यते चिरात्। वेदोपनिषदोक्तं च योगगम्यं सनातनम् इन्द्रियाणि नियम्य यादौ यत वाग्यतमानसः स्वस्तिकाद्यासनयुतो हृदि ध्यानं समारभेत्। नाभिनालं हृदिस्थं च पङ्कजं परिकल्पयेत् रक्तवर्णमष्टदलं चन्द्रसूर्यादिशोभितं समन्तात्कल्पवृक्षेण वेष्टितं कान्तिमत्सदा तन्मध्ये शङ्करं ध्यायेत् देवदैवं जगद्गुरुं। कर्पूरसदृशं चन्द्रशेखरं शूलपाणिनं त्रिलोचनमहादेवं द्विभुजं भस्मभूषितं परार्धभूषणयुतं क्वणन्नूपुरमण्डितं सरत्नमेखलाबद्ध कटिवस्त्रं सकुण्डलं नीलकण्ठं जटावन्तं सकिरीटं सुशोभितं ग्रैवेयादिप्रबन्धड्यं पार्वती सहितं पुरं कृपालुं जगदाधारं स्कन्दादि परिवेष्टितं इन्द्रेण पूजितं यक्ष राजेन व्यञ्जितं विभुं
प्रेतराजस्तुतं नेरानाथेन नमितं मुहुः ब्रह्मणा गीयमानं च विष्णुवन्द्यं मुनिस्तुतं ध्यानमेतन्मया ख्यातं सूतवेदान्तशेखरं सर्वपापक्षयकरं जयसम्पत्तिवर्धनम् अनेन चादृशं तात नास्ति संसारतारकं सर्वध्यानादिकं ध्यानं गोपनीयं सुता त्वया कायवाङ्मानसोत्तं यत् पापमन्यच्च विद्यते तत्सर्वं नाशमायाते ध्यानात् सत्यं वचो मम वेदशास्त्रपुराणानि चेतिहासानि यानि च ध्यानस्य तानि सर्वाणि कलां नार्हन्ति षोडशे प्रेम्णा कुरु महाभाग ध्यानमेतद्विमुक्तिदम् अथ ते वच्म्यहं योगिन् स्तवं सर्वोत्तमं च यत् ब्रह्मस्यैव ऋषिः प्रोक्तो नुष्टुप् छन्दः प्रकीर्तितं शिवो वै दैवतं प्रोक्तं बीजं मृत्युञ्जयं मतं कीलिकं नीलकण्ठश्च शक्ति प्रोक्ताहरस्तथा नियोगः सर्वसिद्ध्यर्थं मुक्तिकामाय वै मतः शिरस्यस्य हृदे पदे कट्यं बाह्वस्तु व्यापके ऋषयदेने क्रमाद्युञ्जित् साङ्गुष्टाङ्गुलिभिषुता मन्त्रन्यासं ततः कुर्यात् क्षिणु चैकाग्रमानवः षडक्षराणि युञ्जेयादङ्गुष्टाद्यङ्गुलेषु च हृदये च शिरस्यैव शिखायां कवचे यथा नेत्रत्रये तथास्त्रे च वर्णं एवं च षट्क्रमात् नमः स्वाहा वसत् हुं च सर्व षट्फट्क्रमो वदेत् मन्त्रन्यासमिमं कृत्वा स्तवन्यासं समाचरेत् शिवं मृडं पशुपतिं शङ्करं चन्द्रशेखरं भवं चैव क्रमादेव मङ्गुष्टादेहृदादिषु सर्वन्यासान् प्रयुञ्जेत चतुर्थे सहितांसुता नमो युतान्नमश्चैव शीर्षादेषु वर्धयेत् शिवं सर्वात्मकं सर्वपतिं सर्वजनप्रियं सर्वदुःखहरं चैव मोहनं गिरिशं भजे कामघनं कामदं कान्तं कालमृत्युनिवर्तकं कलावन्तं कलाधेशं वन्देऽहं गिरिजापतिं परेशं परमं देवं परं ब्रह्म परात्परं परपीडाहरं नित्यं प्रणमामि वृषध्वजं लोकेशं लोकवन्द्यं च लोककर्तारमीश्वरं लोकपालं हरं वन्दे धीरं शशिविभूषणं शिवापतिं गिरिपतिं सर्वदेवपतिं विभुं प्रमथाधिपतिं सूक्ष्मं नम्यहं शिखिलोचनं भूतेशं भूतनाथं च भूतप्रेतविनाशनं भूधरभूपतिं शान्तं शूलपाणिमहं भजे कैलासवासिनं राद्रं फणिराजविभूषणं फणिबद्धजटाजूटं प्रणमामि सदाशिवं नीलकण्ठं दशभुजं त्र्यक्षं धूम्रविलोचनं दिगम्बरं दिशाधेशं नमामि विषभूषणं मुक्तेशं मुक्तिदं मुक्तं मुक्तगम्यं सनातनं सत्पतिं निर्मलं शम्भुं नतोऽस्मि सकलार्थदं विश्वेशं विश्वनाथं च विश्वपालनतत्परं विश्वमूर्तिं विश्वहरं प्रणमामि जटाधरं गंगाधरं कपालाक्षं पंचवक्त्रं त्रिलोचनं विद्युत्कोटिप्रतीकाशं वन्देऽहं पार्वतीपतिं स्फटिकाभञ्जनार्तिघ्नं देवदेवमुमापतिं त्रिपुरारिं त्रिलोकेशं नतोऽस्मि भवतारकम् अव्यक्तमक्षरं दान्तं
मोहसागरतारकं स्तुते प्रियं भक्तिगम्यं सदा वन्दे हरे प्रियम् अमलं निर्मलं नाथमपमृत्यु भयापहं भीमयुद्धकरं भीम वरदं तं नतोऽस्म्यहं हरिचक्रप्रदं योगे ध्येयमूर्तिं सुमङ्गलं गजचर्मं वरधरं प्रणमामि विभूतिदम् आनन्दकारिणं सौम्यं सुन्दरं भुवनेश्वरं काशी प्रियं काशीराजं वरदं प्रणतोऽस्म्यहं श्मशानवासिनं भव्यं ग्रहपीडाविनाशनं महान्तं प्रणवं योगं भजेऽहं दीनरक्षकं ज्योतिर्मयं ज्योतिरूपं जितक्रोधं तपस्विनम् अनन्तं स्वर्गदं स्वर्गपालं वन्दे निरञ्जनं वेदवेद्यं पापहरं गुप्तनाथमतीन्द्रियं सत्यात्मकं सत्यहरं निरीहं तं नतोऽस्म्यहं द्वीपी चर्मोत्तरीयं च शवमूर्धाभिभूषणम् अस्थिमालं श्वेतवर्णं नमामि चन्द्रशेखरं शूलिनं सर्वभूतस्थं भक्तोद्धरण संस्थितं लिंगमूर्ते सिद्धसेव्यं सिद्धसिद्धे प्रदायकम् अनादे निधनाख्यं तं रामसेव्यं जयप्रदं योदादिं यज्ञभोक्तारं वन्दे नित्यं पराभरम् अचिन्त्यमचलं विष्णुं महाभागवतोत्तमं परग्नं परविद्यं च वन्दे वैकुण्ठनायकम् आनन्दं निर्भयं भक्तवाञ्छितार्थप्रदायकं भवानीपतिमाचार्यं वन्देऽहं नन्दिकेश्वरं सोमप्रियं सोमनाथं यक्षराजानिसेवितं सर्वाधारं सुविस्तारं प्रणमामि विभूतिदम् अनन्तनामानमनन्तरूपमनादिमध्यान्तमनादिसत्त्वं चिद्रूपमेकं भवनागसिंहं भजामि नित्यं भुवनादिनाथं वेदोपगीतं विदुशेखरं च सुरारिनाथार्चितपादपद्मं कर्पूरगौरं भुजगेन्द्रहारं जानामि तत्त्वं शिवमेव नान्यं गणादिनाथं शितिकण्ठमाद्यं तेजस्विनं सर्वमनोभिरामं सर्वाज्ञमीशं जगदात्मकं च पञ्चाननं नित्यमहं नमामि विश्वासिजं नृत्यकरं प्रियं तं विश्वात्मकं विश्वविदूतपापं मृत्युञ्जयं बालविलोचनं च चेतः सदा चिन्तय देवदेवं कपालिनं सर्पकृतावतंसं मनोवचो गोचरमं बुजाक्षं क्षमां बुद्धिं दीनदयाकरं तं नमामि नित्यं भवरोगवैद्यं सर्वान्तरस्थं जगदादिहेतुं कालज्ञमात्मानमनन्तपादम् अनन्तबाहोदरमस्तक्राक्षं ललाटनेत्रं भज चन्द्रमौलिं सर्वप्रदं भक्तसुखावहं च पुष्पायुधादे प्रणते प्रियं च त्रिलोकनाथं ऋणबन्धनाशं भजस्व नित्यं प्रणतार्तिनाशम् आनन्दमूर्ते सुखकल्पवृक्षं कुमारनाथं विधृतप्रपञ्चं यज्ञादिनाथं परमप्रकाशं नमामि विश्वम्भरमीशितारम् इत्येवं स्तवमाख्यातं शिवस्य परमात्मनः पापक्षयकरं पुत्र सायुज्यमुक्तिदायकं सर्वरोगहरं मोक्षप्रदं सिद्धिप्रदायकं माङ्गल्यं भुक्तिमुक्त्यादे
साधनं जयवर्धनं सर्वस्तवोत्तमं विद्ये सर्ववेदान्तशेखरं पठस्वानुदिनं तात प्रेम्णा भक्त्या विशुद्धिकृत् गोवास्त्रे बालविप्रादे हन्तन्यत्पापकृत् तथा विश्वासघातचारे च खाद्यपेयादिदोषकः कोटिजन्मार्जितैः पापैरसङ्ख्यातैश्च वेष्टितः अष्टोत्तरशतात् पाठात् शुद्धो भवति निश्चितं महारोगयुतो वापे मृत्युग्रहयुतस्तथा 30 पठनात् सर्वदुःखं विनश्यति राजवस्ये सहस्रं तो स्त्रेवस्ये च तदर्धकं मित्रवस्ये 500 पाठं कुर्यात् समाहिता लक्ष्यपाठात् भवेच्चैव शिव एव न संशय बहुना किमिहोक्तेन भावना सिद्धिदायक पार्वत्या सहितं गिरीन्द्रशिखरे मुक्तामये सुन्दरे पीठे संस्थितमिन्दुशेखरमहर्नाथादिसंसेवितं पञ्चास्यं फणिराजकङ्कणधरं गङ्गाधरं शूलिनं त्र्यक्षं पापहरं नमामि सततं पद्मासनस्थं शिवं पद्मासनस्थं शिवं पद्मासनस्थं शिवम् इति श्री पद्मपुराणे ब्रह्मनारद संवादे शिवस्तवराजः सम्पूर्णः।